विनयसम्पन्नाः विद्यार्जकाः विद्यादातारः अस्माकं त्रिधारा प्रियवीक्षकाः एतस्मिन् नूतन अंके अहम् उमा सविनयं तत्र भवतां भवतीनां च स्वागतं करोमि। नौमि सर्वान् सुहृदः संस्कृतदर्शकान्। प्रतिवर्षं स्वामी विवेकानन्दस्य जयन्ती बालबालकैः सह नाटिक संगीत कार्यक्रमाः भिन्नभिन्नप्रान्तेषु प्रत्यक्षरूपेण अतिवैभवोपेतेन प्रचलन्ति इति सर्वे जानन्ति। परन्तु एतस्मिन् वर्षे अहं भारते नास्मि इति कारणेन अन्तर्जालमाध्यमेन कार्यक्रमान् कर्तुम् उद्युक्ताः स्मः। अयि सरस्वती प्रियाः संस्कृतसुरभारत्याः संस्कृत समुपासनारताः स्वागतं करोमि पुनः भवतां सर्वेषां। स्वागताभिनन्दक्रमे सर्वादौ प्रस्तुमः एतदङ्कीयं धर्मपरायणता प्रबोधकं सुभाषितं। गुरौ न प्राप्यते यत्तन्नान्यत्रापि हि लभ्यते गुरुप्रसादात् सर्वं तु प्राप्नोत्येव न संशयः। तदर्थमेव रामकृष्णपरमहंसः गुरुस्थानं प्राप्य सुप्रसिद्धः प्रख्यातः अभवत्। उत्तम गुरुं प्राप्य स्वामी विवेकानन्दः विश्वविख्यात नायकः सुप्रसिद्धः अभवत्। अतः वयं सर्वे उत्तम गुरुं प्राप्त्यर्थं प्रतिदिनं प्रार्थना कुर्मः। अस्तु, इदानीम् अस्माकं कार्यक्रमानि प्रारम्भं कुर्मः। कृपया शृण्वन्तु, पश्यन्तु, आशीर्वयन्तु। सर्वेभ्यः नमस्कारः। अहं मञ्जुषा। स्वामी विवेकानन्दस्य जन्मदिनसन्दर्भे त्रिधारा द आर्ट्लैण्ड् सांस्कृतिककार्यक्रमाः प्रारम्भं कुर्मः वा? प्रथमं दीपं ज्योति परं ज्योति दीपो ज्योतिजनार्दनः दीपो हरतु मे पापं दीपं ज्योति नमोस्तुते। प्रथमं चिरञ्जीवी आरुषः आदिलाबादतः आगच्छति। विवेकानन्दविषये वदति, शृणुमः। स्वामी विवेकानन्दः। हे सोदरी सोदरमणयः, सुदीर्घायाः कालरात्रेः इदानीम् अन्तिमक्षणाः आगताः। कष्टानि दुःखानि नाशं यान्ति। पवित्रा भूमिरस्माकं। सर्वत्र प्रस्तुतानां मलयवीचिकानां स्पर्शनेन भारतां वा प्रभृतमानस्ति। तस्याः महाशक्तिं रोद्धुं कोऽपि न शक्तः भवति। अस्मान् मातृभूमये सर्वं त्यक्तुं भवन्तः सिद्धः वा? सिद्धाः चेत् अस्मिन् देशे दारिद्र्यस्य अज्ञानस्य रूपं नाशयितुं समर्थाः भवन्ति। भवन्तः अस्माकं देशीयाः सोदराः कोटिशः जनाः क्षुधातुराः कष्टानि अनुभवन्तः सन्निति भवन्तः जानन्ति वा? तेभ्यः भवन्तः परितपन्ति वा? तेभ्यः अश्रुबिन्दुमेकं मोचयन्तः तदा परितपन्ति वा? गिरयः इव विघ्नुः भवन्तु नाम तानतिक्रान्तुं धैर्यसाहसे भवतां स्तः वा? अध्ययनद्वारा ध्यानद्वारा भवतां मनसां रूपनिर्माणं करणीयं। तदेव भवतः वृणुते। अमुं सन्देशं भारतखण्डस्य कोणं कोणं प्रति कः नीतवान् इति भवन्तः जानन्ति वा? सः एव स्वामी विवेकानन्दः। पितरौ नरेन्द्र इति आह्वजनः स्मतम्। नरेन्द्रस्य मातापितरौ विश्वनाथदत्तः भुवनेश्वरी देवी। कलकत्तानगरे 1863 संवत्सरे जनवरी मासे 12 दिनाङ्के नरेन्द्रः जातः। दिनदिन प्रवर्तमानम् अभवत् नरेन्द्रः। एतस्य गुरुः श्री रामकृष्णपरमहंसः। गुरुशिष्योः बान्धव्यम् अधिकम् अभवत्। नरेन्द्रः सन्यासी भूत्वा विवेकानन्दः अभवत्। एषः एव भारतजातेः महान् वरप्रसादः। अमोघं प्रतिस्पन्दनम्। 1893 संवत्सरे सेप्टेम्बर् मासे 11 दिनाङ्के महासभानां प्रारम्भः अभवत्। विविधदेशेभ्यः सहस्रशः प्रतिनिधयः तां सभां प्रति आगतवन्तः। तेषु कनीयान् विवेकानन्दः। अन्ते तस्य समयः आगतः एव। श्रीरामकृष्णं शारदाम्बां च सम्प्रार्थ्य वक्तुमारब्धवान्। अमेरिकादेशीयः सोदरी सोदरमणयः इति मृदुमधुरकण्ठेन सः स्वभाषणम् आरब्धवान्। तेन एकदैव सभायां हर्षध्वानानि दिक्षु व्याप्तानि। निमेषत्रयं यावत् करद्वारद्वयः एवासन्। तेषां स्थगनानन्तरं सः स्वलघुभाषणम् अनुवर्तितवान्। विविधप्रदेशेषु उत्पन्नाः नद्याः सर्वः अपि समुद्रमेव प्राप्नुवन्ति। एवं विविधधर्मेषु जाताः जनाः सर्वे एकमेव भगवन्तं प्राप्नुवन्ति
इति सः उक्तवान्। तत्रत्यानां प्रजानां हृदयसन्निहित इव अभवत् सः। भाषणाय नरेन्द्रस्य उद्धानमात्रेण जनाः हर्षातिरेकेण जयघोषणं कुर्वन्ति स्म। अकिञ्चन जनानां भाग्यहीनानां समुद्धरणाय सम्पन्नाः यावदग्रे नायान्ति, लुण्ठनतत्त्वस्य नाशः यावत् न भवति तावत् भारतदेशस्य श्मशानवाटिका एव भवति। निर्धनकृषिकस्य निराडम्बरपर्णशालातः भारतमातृदेवी नूतनशक्त्या उदयं प्राप्नुयात्। अन्ततो गत्वा विवेकानन्दः 1902 जुलै 4 दिनाङ्के दीर्घनिश्वस्य निद्रां कृतवान्। स्वामी इदानीं नास्ति, तस्य वचांसि तु शाश्वतानि सन्ति। लक्षशः सोदरदेशीयानां स्फूर्तिं दिशन्ति च। धन्यवादः। ధన్యవాదः ऋषः सम्यक् उक्तवान्। अनन्तरं डाक्टर् सुनन्दा, श्रीनन्द्, श्रीनिका बेङ्गलूरुतः आगच्छन्ति, गीतं गायन्ति। జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. చేయి చేయి కలిపి మన భవిత బాట తెలిపి నడుం కట్టి భుజం తట్టి నడవాలి అందరం. జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. నేటి విద్య సారం భౌతిక సుఖముల తీరం పాశ్చాత్యపు వరవడిలో నిజ సంస్కృతి నిస్తేజం. వ్యక్తిలోని శక్తిని మేల్కొల్పుటయే విద్యలని ఘోషించిన నరేంద్రుని మాట బాట కావాలి జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. ఉన్మాదపు మార్గంలో యువతాడుగులిడకుండా ఉప్పొంగే యువశక్తిని చెడు తలపులు పడకుండా దేశహితమే లక్ష్యంగా యువలోకం కదలాలి. తమ గమ్యం చేరు వరకు ఆగకుండా సాగాలి జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. తమ సౌఖ్యం త్యజించి కరుల కొరకు తపించి దీనజనుల ఉద్ధరణకు మనమంకితమవ్వాలి. కొండలలో అణగారిన గుండెలలో కొలువుంటూ నరుడే నారాయణుడని తలచి సేవ చేయాలి జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. ఆధ్యాత్మిక వెలుగులతో నైతికత్వ విలువలతో ప్రతి ఇల్లు హిందుత్వపు లోగిరిగా మారాలి. ఈ జాతికి వారసులై గర్వంగా శివమెత్తి భరతమాత వైభవాన్ని లోకమంత చాటాలి జ్ఞానకణి వివేకుని సుందర స్వప్నం సాకారం చేయుటకై కావాలి యత్నం. కావాలి యత్నం. बहु उत्तममस्ति, धन्यवादः। इदानीं चिरञ्जीवी आमुक्ता आदिलाबादतः आगच्छति, एका कथा वदति, शृणुमः। एका कथा। कृष्णः गोपी च। कृष्णः गोकुले वसति। प्रतिदिनं गोप्याः तेन सह नृत्यन्ति। कृष्णः वेणुगानमपि करोति। तदा मृगाः पक्षिणः च मधुरं गानं श्रोतुम् आगच्छन्ति। कृष्णः गोकुलस्य प्रियः। सर्वे तस्मै क्षीरं दधि च यच्छन्ति। एका गोपी सर्वदा कृष्णमेव स्मरति। प्रतिदिनं क्षीरं दधि च विक्रेतुं वीथ्यां गच्छति। यदा सा वीथ्यां गच्छति तदा सा कृष्णमेव स्मरति, स्वकार्यं विस्मरति। एकदा सा क्षीरं दधि न
सख्यः तदा हसन्ति। सा गोपी लज्जिता भवति, परन्तु कृष्णः तत्र आगच्छति। तं दृष्ट्वा सन्तुष्टः भवति। धन्यवादः। बहु उत्तमं मत्स्यामुक्ता, धन्यवादः। अनन्तरं लघुबालिका पञ्चाङ्गुल अवन्तिका आगत्य संस्कृतपदानि वदति। शृणुमः। मम नाम अवन्तिका। केशाः चिन्न चिबुकम् कण्ठः ग्रीवा कर्णः भुजस्कन्धः वक्षस्थलम् उदरम् अंके ऊरु जानु पादौ हस्तौ अंगुल्यः पंच सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः। धन्यवादः अवन्तिका। इदानीं चिरञ्जीवी जाह्नवी हर्षिता चीरालतः आगत्य गीतं गायतः। शृणुमः। नमस्कारः, मम नाम जाह्नवी। मम नाम हर्षिता। మనదేహి ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. మనదేహి ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. హిమనగము సహస్రమై జాహ్నవి జాగృత జరిగే బదరి వనమే శిరమై మలయ శ్రేణియే కరమై పరమేశ్వరు శోభిల్లిన పవిత్ర పావన దరే. మనదే ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. హల్దిఘాటిలోనున్న రానామయమైన ధూళి దేశభక్తి ప్రేరణకై రాజపుత్రని వారి సమర్థ చైతన్యానికి శివుని వెనుక మావలి. యుగ యుగాల వైభవాలు మ్రోగించెను కాహలి. మనదే ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. శ్రీనగరం సింధూరం కేరళ పదమంజీరం కన్యాకుమారిలో యోగిక మూలాధార శబరిమలై జ్యోతులతో వెలిగించిన దీపాలకు మానస సరోవరంలో సుధా సింధు సాకారం. మనదే ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. మనదే ప్రవహించే నిత్య సంస్కృతి, మనదే సువిశాలమైన భవ్య భారతి. మనదే సువిశాలమైన భవ్య భారతి. ధన్యవాదాలు. धन्यवादः बालिका। इदानीम् अरविन्द घोष वर्यस्य विषये वदन्ति। बेङ्गलूरुतः आगत्य डॉक्टर सुनन्दा, श्रीनन्द, श्रीनिका, निरुपमा वदन्ति। शृणुमः। नमस्कारः। अहमिदानीम् अरविन्दयोगिनम् अधिकृत्य यथाशक्ति सरलसंस्कृतभाषायां वदिष्यामि। कृपया शृण्वन्तु। अयं योगीश्वरः आगस्ट् 15 दिनाङ्के 2788 जन्म प्राप्तवान्। एतस्य मातापितरौ स्वर्णलता देवी डॉक्टर कृष्णधन घोष। अस्य प्राथमिकविद्याभ्यासः डार्जिलिंग अनन्तरं लण्डन् नगरे सेण्ट् पाल्स् पाठशालायां पठितवान्। यदि वयम् अरविन्दमहाशयस्य जीवितं परिशीलयामः, सः आङ्ग्लेयदेशे आङ्ग्ले एव अत्यन्तं
विलासमयम् अभारतीयं च जीवनम् अयापयत्। तदापि अन्ततो गत्वा तस्य पितृपादानाम् आशयान् विरुध्य हिन्दू धार्मिक सांस्कृतिक जीवनम् अवगाह। भारत स्वातन्त्र्य संग्रामे विप्लवकारः इव आन्दोलनं कृतवान्। एवं देशभक्तिपूर्णये पारमार्थिकं च जीवनं याप्य अनन्तरम् आध्यात्मिकसाधने साक्षात्कारम् अनुभूय हिन्दू धर्म सौरभं यावत् प्रपञ्चे प्रसारितवान्। ICS उत्तीर्णानन्तरं ब्रिटिश् प्रभुत्वस्य सेवाम् अहं नैव करिष्यामि इति निश्चिन्त्य तत् उद्योगं न अङ्गीकृतवान्। तदारभ्य सः भारतदेशे बहुषु स्थलेषु उद्योगं कृतवान्। अनन्तरं भारतजातीय काङ्ग्रेस् नायकः भूत्वा बन्किं चन्द्र चटर्जी साहित्यम् अधीत्य विप्लवोद्यमम् आरब्धवान्। तत् परित्यज्य सः कलकत्तानगरे भवानीमन्दिरं निर्माप्य विप्लवस्य केन्द्रस्थानम् अकरोत्। वयं सर्वेपि जानीमः यत् अद्यैव अस्माकं भारतस्य स्वातन्त्र्यदिवसः तथा अस्मिन् दिने एव अरविन्दयोगिवर्यस्य जन्मदिवसः अपि। अस्य महर्षेः देशभक्तिः असामान्य आसीत्। एषः घण्टापथम् उक्तवान् यत् मम जन्मदिवसे एव भारतदेशः अवश्यं स्वातन्त्र्यं प्राप्नोति इति। अरविन्दस्य दृढविश्वासः यत् विश्वशक्तिरेव महेश्वरी, महाकाली, महासरस्वती, महालक्ष्मी इति रूपैः जगत् परिपालनं करोति इति। अनन्तरं सावित्री नामकं विश्वविख्यातग्रन्थं रचितवान्। अयं महानुभावः स्वातन्त्र्ययोद्धानाम् एकस्मिन् हस्ते भगवद्गीताम् अन्यस्मिन् हस्ते खड्गं च गृहीत्वा एवं प्रतिज्ञाम् अकारयत्। अहं भारतमातृ दास्यशृङ्खलाः छित्त्वा ताम् अस्मात् दुष्टपरिपालनात् विमुक्तिं साधयितुं मनसा वाचा कर्मणा भवानी मातृनाम्ना प्रतिज्ञा करोमि। किञ्चित् कालानन्तरं 85-90-शततमवर्षे डिसेम्बर् 5 दिनाङ्के दिवङ्गतः। इदमेव अस्य महायोगिनः संक्षिप्तजीवितविषयः। भारत माता की जय। धन्यवादः। धन्यवादः सुनन्दा भगिनी। अनन्तरं विजयवाडतः आगत्य गीतं गायन्ति, शृणुमः। बालः। इदानीं चिरञ्जीवी
मेघचन्द्राणि आगत्य स्त्री-पुरुषविषये वदति। शृणुमः। नमस्कारः। मम नाम के मेघचन्द्राणि। समाजे स्त्री-पुरुष-विवक्षा त्यजन्तु। यः कोऽपि व्यत्यासः अस्ति चेत् सा केवलं देहसम्बन्धितः एव। आत्मानः ताः सह भेदः नास्ति। स्त्री-पुरुषेषु इतरचराचरभूतेषु अन्तर्यामिरूपेण स्थितम् एकमेव तत्त्वम् एव। अद्यापि सीता सावित्री इत्यादि पतिव्रतानां जनयित्री भरतभूमिः ताः सुशील सम्पन्नान् सेवाभावान् क्षमागौरवयुतान् महिलाजवान् उत्पादयन्ति एव अस्ति। प्रपञ्चे अन्यत्र कुत्रापि सीता साहसः पतिव्रताः शब्दार्थः महिलाः नैव हस्यन्ते खलु। भारते महिलाः एव लज्जा अभिमानः इत्यादि मनोज्ञगुणाः अस्माकं गोचरन्ति आनन्दकराः भवन्ति। धन्यवादः। धन्यवादः बालिका। अनन्तरं चिरञ्जीवी ख्याति सर्वोदय आन्दोलनविषये वदति। शृणुमः। नमस्कारः। मम नाम केकेआदि विद्युत्। सर्वोदय आन्दोलनं गान्धी महात्मनः अत्यन्त आत्मीयः शिष्यः आचार्य विनोबा भावे अयं ब्रिटिश् परिपालनसन्दर्भे बहुवर्णानि यावत् कारागारे निबद्धः। तस्मिन् एव सन्दर्भे अत्यन्त प्रमुख उपन्यासः गीताप्रवचनानि इति रूपेण प्रकटिताः। ते प्रसङ्गाः पुस्तकरूपेण सर्वासु देश-विदेश-भाषासु प्रसृताः। कारागारगृहात् बहिरागमनानन्तरं विश्वविख्यातोद्यमं भूदानोद्यमं स्वीकृत्य भारत, पाकिस्तान, बांग्लादेश इत्यादि बहुषु देशेषु निर्धनेभ्यः कर्षकेभ्यः स्व भूमेः वितरणं कारितवान्। कथमित्युक्ते तस्य गीताप्रवचन श्रवणानन्तरं मानवसेवा एव माधवसेवा इति अवधार्य अनेक राजाधिराज कोटीश्वराः भूस्वामिनस्य स्वेच्छया स्वप्रेरण्य सन्तोषेण च तेषां भूमिर्धन कनक वस्तु वाहनानि च विराळं दत्तवन्तः। अस्य आन्दोलनस्य नाम सर्वोदयः। गीताप्रवचन पुस्तकम् अत्यन्त दुर्जनान् राक्षसान् अपि बन्दी पोटुचोरान् अपि सन्मार्गे प्रावर्तयत्। धन्यवादः। धन्यवादः ख्याति। इदानीं लघुबालिका आगत्य गीतं गायति। शृणुमः। नमस्कारः। मम नाम बालश्रीकृति। ई देशं मन देशं स्वतन्त्र भारतदेशं महनीयुल त्यागफलम् इలలో కలలో బంగారు స్వర్గం। ఈ దేశం మన దేశం స్వతంత్ర భారతదేశం వేదాలన్నీ వెలసిన దేశం వీరుల గన్న పుణ్య ప్రదేశం వేదాలన్నీ వెలసిన దేశం వీరుల గన్న పుణ్య ప్రదేశం అనేక మంది దేశ నాయకులు గరించి పట్టిన భారతదేశం అనేక మంది దేశ నాయకులు గరించి పట్టిన భారతదేశం ఈ దేశం మన దేశం స్వతంత్ర భారతదేశం మహనీయుల త్యాగఫలం ఇలలో కలలో బంగారు స్వర్గం ఈ దేశం మన దేశం స్వతంత్ర భారతదేశం। ధన్యవాదः। धन्यवादः बालिका। इदानीं स्वीडन्तः एका बालिका आगत्य गीतं गायति। शृणुमः। वेददात्री नाननेत्री सस्यपूर्णा स्वर्णगर्भा वीरराज्ञी विश्वविनुता विजयमन्दुमोहिन्दुमाता वेददात्री नाननेत्री सस्यपूर्णा स्वर्णगर्भा वीरराज्ञी विश्वविनुता विजयमन्दुमोहिन्दुमाता निन्ने तलुतुमु निन्ने कोलुतुमु నీ మహోన్నతి కోరుకుందుము
ముని విజయమునకై నదచెదము కర్తవ్య పదమున వేదధాత్రి నాననేత్రి సస్యపూర్ణ స్వర్ణగర్భ వీరరాజ్ని విశ్వవినుత విజయమందుము హిందూ మాత ప్రాణధనమానములు పూజ ప్రసవములు కాని మహోజ్వల పాదపింతిన లమకరింతుము బ్రతుకు సార్థక పరుచుకుందుము వేదదాత్రి నాననేత్రి స్వస్య పూర్ణ స్వర్ణగర్భ వీరరాజ్ని విశ్వవినుత విజయమందుము హిందూ మాత కోటి గొంతుల నొక్కే స్వరముగా పాదెదముని విజయ గీతిక నాదెదముని విజయ ధ్వజమును నలుగు చెరగుల నీదరాస్తలి వేదధాత్రి నాననేత్రి సస్యపూర్ణ స్వర్ణగర్భ వీరరాజ్ని విశ్వవినుత విజయమందుము హిందూ మాత జయము హిమగిరి శ్రీగిరీత జయము సింహల పాతపీత జయము సురసమాధీరపుత్రి జయము భారత దివ్యదాత్రి వేదధాత్రి నాననేత్రి స్వస్య పూర్ణ స్వర్ణగర్భ వీరరాజ్ని విశ్వవినుత విజయమందుము హిందూ మాత. ధన్యవాదः बालिका, बहु उत्तमम् अस्ति. इदानीं चिरञ्जीवी शशि आगत्य स्वामी विवेकानन्दसूक्तिः वदति. शृणुमः. नमस्कारः. मम नाम के शशिचन्द्रश्री. स्वामी विवेकानन्दः सूक्तिः. भरतभूमिरे यावत् प्रपञ्चे परं पवित्रदेशम् इति अत्र कृतं स्वल्पमपि कार्यं सहस्रगुणं फलितं दास्यति इति अस्माकं पूर्वजनं विश्वासः. विश्वे या कापि धन्यभूमिः पुण्यभूमिः इति कापि अस्ति चेत् सा अस्माकं भरतभूमिरेव. सर्वः अपि प्राणी तस्य लक्ष्यसिद्धे पूर्व भगवत् सातृत्यं पूर्वं च अस्मामेव भूमै अवश्यं जन्म प्राप्नुयात्. जयतु भारतं, जयतु संस्कृतं. धन्यवादः. अनन्तरं सान्वी, हासिनी, श्रेया चीरालतः आगत्य गीतं गायन्ति. शृणुमः. नमस्कारः. मम नाम श्रिया. नमस्कारः. मम नाम हासिनी. नमस्कारः. मम नाम सान्वी. చేతలోని సారమిదే భవితలోని భావమిదే దీనగాథ విజయగాథలెన్ని భిన్న మూలమిదే వందే మాతరం వందే మాతరం వందే మాతరం అంటోంది మాతరం. చేతలోని సారమిదే భవితలోని భావమిదే వీరగాథ
अनन्तरं चिरञ्जीवी जिष्णुतेज आदित्य आगत्य मदन मोहन मालवीयस्य विषये वदतः शृणुमः। नमस्कारः। मम नाम ज्योतिरादित्यः। मम नाम जिष्णुतेजः। मदन मोहन मालवीयस्य विचारधारा। वयम् इदानीं मदन मोहन मालवीयस्य देशभक्तिपूरित वचनानि वदिष्यामः, शृण्वन्तु। अयं महानुभावः विश्वविख्यात काशी हिंदू विश्वविद्यालयस्य निर्मातः। हिन्दून् सर्वान् एकसूत्रे निबद्धुं प्रयत्नं कृतवान्। परमेश्वरे विश्वासी भव, पशुपक्ष्यादिषु अनुरागं दर्शय, निर्धनेषु दुर्बलेषु च कृपां दर्शय, आपन्नेषु सहायं कुरु, कस्मिन्नपि क्रूरातं मा प्रदर्शय, स्वच्छं जीवनं यापय, पवित्रं गोमातरं रक्ष, अन्येषां सम्पदां मा हर, तमकार्याणि सत्फलदानि, दुष्कार्याणि दुष्फलदानि, आत्मस्थैर्यं विश्वासश्च सर्वेषां भवेत्, अन्येषां विषये दुर्वचनानि मा वद, स्वाभिप्रायभेदेऽपि प्रतिवादिनाम् अभिप्रायान् चिन्तय, कस्मादपि मा भैषीः त्वां दृष्ट्वापि न कोऽपि भीतं प्राप्नुयात्। भारतदेशम् अस्माकं मातृभूमिः। अस्माभिः भगवतः अनुग्रहेण लब्धा एषा भूमिः अतिपवित्रा नित्या ऋजुवर्तनेन च एतस्या भूमेः सेवां कुरु। भारतं नाम इंडिया, इंडिया नाम हिंदुस्तानम्। भगवतः आशिषः प्राप्तवन्तः एव अत्र भारते जायन्ते। हैन्दवधर्मः महोन्नतः। भारतीय आध्यात्मिक जीवन पद्धतिः एव श्रेष्ठा। विश्वे सन्मार्गे चर, सत्कर्माणि कुरु, मुक्तिं प्राप्नुहि इति भगवतः निर्देशं प्रकटयति सा। तत् लक्ष्यं प्राप्तुं भगवान् धर्मक्रमम् अस्मभ्यं प्रसादितवान्। ब्रह्मचर्यं, गृहस्थधर्मम्, आश्रमवासं, सन्यासम् इति धर्मान् क्रमेण आचरन् मानवः स्वयं धन्यो भवति। एतान् नैतिकधर्मान् शाश्वतं कक्षितुश्च शक्नोति मानवः। केवलं स्वसुखाय जीवन् मानवः पशुसमानः भवति। सर्वेपि स्वदेशार्थं, धर्मार्थं, परार्थं च जीवे। विश्वे अत्यन्त पुरातन ग्रन्थाः वेदाः एव। पाश्चात्यविज्ञाः अपि एतं विषयम् अङ्गीकृतवन्तः। सृष्टे पूर्वं विश्वः सर्वोऽपि गाढान्धकारमयः। स्वदिव्यतेजसा भगवान् विश्वस्य प्रकाशं दत्तवान्। भगवान् प्रकाशे एव अनुरागी। मानवः अस्मिन् ज्योतिर्मयमार्गे एव व्रजेत्, तदर्थं साधनमपि कुर्यात्। श्रीमालवीयेन अस्मभ्यं प्रदत्तः चिरस्मरणीयः सन्देशः एषः एव। जयतु भारतं, जयतु संस्कृतम्। धन्यवादः। धन्यवादः बालौ। इदानीं चिरञ्जीवी जिष्णुतेज आगत्य गीतं गायति, शृणुमः। हिन्दुराष्ट्रसङ्घटकं सुजनवन्दनीयम्, केशवं स्मरामि सदा परमपूजनीयम्। हिन्दुराष्ट्रसङ्घटकं सुजनवन्दनीयम्, केशवं स्मरामि सदा परमपूजनीयम्। राष्ट्रमिदं हिन्दूनां खलु सनातनम्, विघटनया जातं चिरदास्य भाजनम्। दुःखदैन्यपीडितमिति पीडितहृदयम्,
केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् भगवद्वज एव राष्ट्रगुरुरयं महान् देशोऽयं खलु देवो जगति महीयान् बोधयन्तमिति तत्त्वं सतता स्मरणीयम् केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् वीरव्रतमेव परम् धर्मनिधानम् सुशीलमेव लोकेऽस्मिन् परमनिधानम् उपनिषन्तमिति सारम् दृढमाचरणीयम् केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् नेतुम् निजराष्ट्रमिदम् परमवैभवम् नयनविनयमन्तर्गतसकलभेदभावम् सङ्गमन्त्रमिति जपन्तमेकमेशनीयम् केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् नेतुम् निजराष्ट्रमिदम् परमवैभवम् नयतविलयमन्तर्गतसकलभेदभावम् सङ्घमन्त्रमिति जपन्तमेकमेशनीयम् केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् हिन्दुराष्ट्रसङ्घटकम् सुजनवन्दनीयम् केशवं स्मरामि सदा परमपूजनीयम् केशवं स्मरामि सदा परमपूजनीयम् केशवं स्मरामि सदा परमपूजनीयम् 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 धन्यवादः बाला, बहु उत्तममस्ति। अनन्तरं चिरञ्जीवी आरुषः आदिलाबादतः आगत्य गीतं गायति। शृणुमः। भुवमवती नानाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् भुवमवती नानाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् शिरसि हिमालयमुकुटविराजित पादे जलधि जलेन परिप्लुत मध्ये गङ्गा परिसरपूता भारतधरणीयम् मामकजननीयम् भुवमवती नानाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् काश्मीरेषु च वर्षति तुहिनं राजस्थाने प्रदहति पुलिनं मलयस्थाने वाति सुपवनः भारतधरणीयम् मामकजननीयम् भुवमवती नानाकस्पर्धिनि
भारतधरणीयम् मामकजननीयम् नानाभाषि जनाश्रयधात्री विविधमतानां पोषणकर्त्री नानाक्षेत्रातीर्थसवित्री भारतधरणीयम् मामकजननीयम् भुवमवती नानाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् पुण्यवतामियमेव पिनाकः पुण्यजनानां रुद्रपिनाकः पुण्यपराणामाशयलोकः भारतधरणीयम् मामकजननीयम् भुवमवती नानाकस्पर्धिनि भारतधरणीयम् मामकजननीयम् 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 ధన్యవాదः అనుషः. धात्री भाग्यनगरतः आगत्य गीतं गायति. शृणुमः. సౌఖ్యాలకు నిలయము స్వర్గసీమ మనకేల వాత్సల్యము పంచేచ్చు మాతృభూమి ఉండగా మాతృభూమి ఉండగా సౌఖ్యాలకు నిలయము స్వర్గసీమ మనకేల వాత్సల్యము పంచేచ్చు మాతృభూమి ఉండగా మాతృభూమి ఉండగా దేవతని దేశాన దేహదారులౌదురట జపతప సాధనలు చేసి జన్మరహితలౌదురట దేవతని దేశాన దేహదారులౌదురట జపతప సాధనలు చేసి జన్మరహితలౌదురట మరల మరల మానవులై ఇటకు వచ్చిపోవునట మరల మరల మానవుడి ఇటకు వచ్చిపోవునట మంచి దారి బ్రోచి దుర్మార్గులను తుంచువట మంచి దారి బ్రోచి దుర్మార్గులను తుంచువట సౌఖ్యాలకు నిలయము స్వర్గసీమ మనకేల వాత్సల్యము పంచేచ్చు మాతృభూమి ఉండగా మాతృభూమి ఉండగా అక్షరలవి అక్షరుల సొబగులు మాకేల తుంబురాది గంధర్వుల గానాల వేళ అక్షరులవి అక్షరుల సొబగులు మాకేల తుంబురాది గంధర్వుల గానాల వేళ కన్న తల్లి కన్నీటి కరములతో తుడిచెదను కన్న తల్లి కన్నీటి కరములతో తుడిచెదను వృత్తంతలు మేటి ఆమె ఉల్లమురంజల చేతం వృత్తంతలు మేటి ఆమె ఉల్లమురంజల చేతం సౌఖ్యాలకు నిలయము స్వర్గసీమ మనకేల వాత్సల్యము పంచేచ్చు మాతృభూమి ఉండగా మాతృభూమి ఉండగా సౌఖ్యాలకు నిలయం స్వర్గసీమ మనకేల. ధన్యవాదः బాలిక. చిరంజీవి అనన్య స్కాట్లాండ్తः ఆగత్య గీతం గాయతి. నమస్తే, నా పేరు అనన్య చిగురుపాటి. నా వయసు 11 సంవత్సరాలు. నేను నా అమ్మ నాన్నతో స్కాట్లాండ్లో ఉంటున్నాను. నేను పాడే పాట పాడుదాం పాడుదాం. లెట్స్ బిగిన్. పాడుదాం పాడుదాం భారతి జయ గీతం, పాడిపోని వైభవాల పావన సంగీతం. పాడుదాం పాడుదాం భారతి జయ గీతం, పాడిపోని వైభవాల పావన సంగీతం. వేద శారదాంబ వేలు శృతి చేసిన పల్లవి, సకల విశ్వసేయమే స్వర సంచారము దీనికి. వేద శారదాంబ వేలు
పులుకు ఈ పుడమిని పలకను ఆ ప్రణవమే, ప్రతి పులుకు ఈ పుడమిని పలుకును ఆ ప్రణవమే. ఈ దేశపు దేహము ప్రత్యనవు ఆగానమే, ఈ దేశపు దేహము ప్రత్యనవు ఆగానమే. తలలోంచి తలలన్నీ విరబూసే విరులన్నీ, తలలోంచి తలలన్నీ విరబూసే విరులన్నీ, పదలంచే అలలన్నీ పాడుదు ఆగానమే, పదలంచే అలలన్నీ పాడుదు ఆగానమే. పాడుదాం పాడుదాం భారతి జయ గీతం, పాడిపోని వైభవాల పావన సంగీతం. ఈ పొలాల పంట సిరులు తరగని శ్రీరాగం, ఈ పొలాల పంట సిరులు తరగని శ్రీరాగం. ఈ కోనల నాగుల బుస శంకరాభరణం, ఈ కోనల నాగుల బుస శంకరాభరణం. ఈ చందన శీతల పవనాలలోల హిందోళం, ఈ చందన శీతల పవనాలలోల హిందోళం. ఈ సుందర కాననాల కళ్యాణి గమనం, ఈ సుందర కాననాల కళ్యాణి గమనం. పాడుదాం పాడుదాం భారతి జయ గీతం, పాడిపోని వైభవాల పావన సంగీతం. ప్రళయ ప్రభంజటమిచ్చట శివరంజనిగా, ప్రళయ ప్రభంజటమిచ్చట శివరంజనిగా. ప్రతి ప్రభాతు భూపాలం శివ సూజనగా, ప్రతి ప్రభాతు భూపాలం శివ సూజనగా. పాడుదాం పాడుదాం భారతి జయ గీతం, పాడిపోని వైభవాల పావన సంగీతం. धन्यवादः अनन्या. चिरञ्जीवी मनोन्मणि आगत्य झान्सी लक्ष्मीबाई विषये वदति. शृणुमः. नमस्कारः, मम नाम मनोन्मणि. अहमिदानीं झान्सी लक्ष्मीबाईम् अधिकृत्य यथाशक्ति सरलसंस्कृतभाषायां वदिष्यामि. कृपया शृण्वन्तु. एष 1835 वर्षे नवम्बर् मासे 19 दिनाङ्के मनुभाई जन्म प्राप्तवती. माता भागीरथीबाई, पिता मोरोपन्तः. मनुभाई माता इव अत्यन्तं सुन्दरी, मुखे राजवैभवं च दृश्यते स्म. मनुभायाः 4 वर्षवयस्यैव तस्याः माता दिवङ्गता. अतः पुत्र्याः पालनपोषणादिभारः सर्वोऽपि पितरि मोरोपन्तेव पतितः. सामान्यविषये सः खड्गचालनम्, अश्वचालनम्, गोलकस्य प्रयोगादि सर्वविद्याः अपि अभ्यासितवान्. ईशवीय 1842 वर्षे झान्सीराजेन गङ्गाधररावेन सह मनुभायाः विवाहम् अभवत्. तेन विवाहेन एक निर्धनब्राह्मणबालिका झान्सीराज्ञी लक्ष्मीबाई जाता. गवर्नर जनरल डलहौसी इत्यस्य क्रूरपालनम्, सन्तानं नास्तीति कारणतः यदा लक्ष्मीबाई बहिः गच्छति स्म तदा सा पुरुषवेषं धरति स्म. अयसा निर्मितं शिरस्त्राणं धृत्वा तस्योपरि उष्णेशं वेष्टयति स्म. वक्षस्थले अपि अयः कवचं धरति स्म. तस्याः पार्श्वद्वये उशुण्डे छुरिका च भवति स्म. अग्निज्वाला गीतैः, उत्सवैः, मनोरञ्जककार्यक्रमैः सैन्ये असन्तृप्तिः. फेब्रुवरी मासे पूर्णिमानन्तरम् एकस्मिन् दिने तात्यातोपेराण्यं मेलितुमागतवान्. हृदये गाहितानि शूलानि इतोपि कियत्कालं. हे वीरसैनिकाः, उत्तिष्ठन्तु, न्यायं प्राप्तुम् आत्मसमर्पणाय सिद्धा भवन्तु. केचन दुष्टपालकाः एतं देशं दास्यतायां क्षिप्तवन्तः. तान् बहिष्कुर्वन्तु, देशं स्वतन्त्रं कुर्वन्तु, स्वीयाधिकारान् रक्षन्तु.
कश्चन आङ्ग्लसैनिकाः अत्यन्तसमीपमागतवान्। तस्याः वक्षस्थलं लक्ष्यीकृत्य बलं क्षिप्तवान्। राज्ञी तं सैनिकाः सखड्गेन खण्डितवती। रक्तं प्रवहति स्म। केनचन आङ्ग्लसैनिकेन प्रयुक्तं गोलकं तस्याः दक्षिणभुजं प्रविष्टम्। तत्क्षणे वामहस्तेन खड्गेन सा तस्याः शिरं खण्डितवती। लक्ष्मीबाई केवलं 22 वर्षाणि जीवितवती। गाढान्धकारे काचित् विद्युल्लता इव तिरोभूतः। एतदेव झान्सीलक्ष्मीबाय्याः साहसोपेतजीवितम्। धन्यवादः। धन्यवादः बालिका। अनन्तरं चीरालतः आगत्य भगिन्यौ नाट्यं कुरुतः। पश्यामः। इदानीं हिन्दुपूरतः आगत्य बालिकाः नाट्यं कुर्वन्ति। पश्यामः। जयोस्तुते
शिवास्पदे शुभदे स्वतन्त्रते भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे जयोस्तु ते श्रीमहन्मङ्गले शिवास्पदे शुभदे स्वतन्त्रते भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे राष्ट्राचे चैतन्यमूर्त तू नीती संपदांची राष्ट्राचे चैतन्यमूर्त तू नीती संपदांची स्वतंत्रते भगवती श्रीमती राज्ञी तू त्यांची परवशतेचा प्रभात तुझे आकाशी होशी स्वतंत्रते भगवती चांदणी चमचमलकलकशी वन्दे त्वामहं यशोयुतां वन्दे जयोस्तु ते श्रीमहन्मङ्गले शिवास्पदे शुभदे स्वतन्त्रते भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे कुसुमांच्या गालावरच्या कुसुमी किंवा कुसुमांच्या गाली स्वतंत्रते भगवती तूच जी विलसत से लाली स्वतंत्रते भगवती तूच जी विलसत से लाली सूर्याचे तेज उददिते गांभीर्य तुझे स्वतंत्रते भगवती अन्यथा ग्रहण नष्टतेजी वन्दे त्वामहं यशोयुतां वन्दे जयोस्तु ते श्रीमहन्मङ्गले शिवास्पदे शुभदे स्वतन्त्रते भगवति त्वामहं यशोयुतां वन्दे यशोयुतां वन्दे धन्यवादः बालिकाः बहु उत्तममस्ति इदानीं विजयवाडतः आगत्य बालिकाः नाट्यं कुर्वन्ति पश्यामः जयति शान्तगत सकुन्त दिव्यगान परितोषण जयति शान्तगत सकुन्त दिव्यगान परितोषण जयति शान्तगत सकुन्त दिव्यगान परितोषण जय गायक वैतालिक गणविशाल पदविहरण जय गायक वैतालिक गणविशाल पदविहरण जय गायक वैतालिक गणविशाल पदविहरण जय गायक वैतालिक गणविशाल पदविहरण
ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತತ್ತ ಜಂ ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತತ್ತ ಜಂ ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತಕ ದಿಮ್ಮಿ ತಕ ಜಣ್ಣು ತತ್ತ ಜಂ ತದಿಕಿಟ ತೊಂ ತಕ ತದಿಕಿಟ ತೊಂ ತಕ ದಿಕ್ಕ ಕಟಕ ತರಿಕಿಟ ತೊಂ ದ ಜಯ ಗಾಯಕ ವೈದಾಳಿಕಗಳ ವಿಶಾಲ ಪದವಿಹರಣ ತಕ್ಕಿಟ ತಕ ದಿಕ್ಕಿಟ ತಕ ತೊಂಕಿಟ ತಕ ತಜ್ಜಂ ತಕ್ಕಿಟ ತಕ ದಿಕ್ಕಿಟ ತಕ ತೊಂಕಿಟ ತಕ ತಜ್ಜಂ ತಕ್ಕಿಟ ತಕ ತಜ್ಜಂ ತಕ್ಕಿಟ ತಕ ತಜ್ಜಂ ತದಿಕಿಟ ತೊಂ ತತ್ತ ತಕ ದಿಕ್ಕು ತಕ ತದಿಕಿಟ ತೊಂ ತ ಜಯ ಗಾಯಕ ವೈದಾಳಿಕಗಳ ವಿಶಾಲ ಪದವಿಹರಣ ತ ತ ಝಂ ತ ಝಂ ತ ತ ಝಂ ತ ಝಂ ತ ತ ಝಂ ತ ಝಂ ತರಿಕಿಟ ತೊಂ ತರಿಕಿಟ ತೊಂ ತರಿಕಿಟ ತೊಂ ಜಯ ಗಾಯಕ ವೈದಾಳಿಕಗಳ ವಿಶಾಲ ಪದವಿಹರಣ ಜಯ ಮದೀಯ ಹೃದಯ ಗೇಯ ಚುಂಬಿತ ಸುಂದರ ಚರಣ ಜಯ ಮದೀಯ ಹೃದಯ ಗೇಯ ಚುಂಬಿತ ಸುಂದರ ಚರಣ ಜಯ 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 ಪ್ರಿಯ ಭಾರತ ಜನಯಿತ್ರಿ ದಿವ್ಯ ಧಾತ್ರಿ ಜಯ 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 ಪ್ರಿಯ ಭಾರತ ಜನಯಿತ್ರಿ ದಿವ್ಯ ಧಾತ್ರಿ ಜಯ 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 ಶತ ಸಹಸ್ರ ನರ ನಾರಿ ಹೃದಯ ನೇತ್ರ ಜಯ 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 ಶತ ಸಹಸ್ರ ನರ ನಾರಿ ಹೃದಯ ನೇತ್ರ ಜಯ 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 ಶತ ಸಹಸ್ರ ನರ ನಾರಿ ಹೃದಯ ನೇತ್ರ ಜಯ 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 ಪ್ರಿಯ ಭಾರತ ಜನಯಿತ್ರಿ ದಿವ್ಯ ಧಾತ್ರಿ ಜನಯಿತ್ರಿ ದಿವ್ಯ ಧಾತ್ರಿ ಜನಯಿತ್ರಿ ದಿವ್ಯ ಧಾತ್ರಿ धन्यवादः बालिकाः बहु उत्तममस्ति इदानीं विजयवाडतः आगत्य बालिकाः नाट्यं कुर्वन्ति भला भला
ధన్యవాదः బాలికాः. अन्तिमकार्यक्रमं नाट्यं दृष्टवन्तः खलु? पुनः एका नूतनकार्यक्रमे मिलामः. तावत्पर्यन्तं विरामं. शुभरात्रि. राम राम.